भवामहे प्रियाणां त्वा प्रियपतिगुं भवामहे महीनां त्वा निधिपतिगुं भवामहे वशो ममताहं जाने गर्भधमा त्वं जासि गर्भधम्मा गायत्री दृष्टुप जगद्या निष्ठुप पन्त्या सह बृहद्गृहेहा ककुत्सूची विहेशं व्यन्दतवा तुर्पदाजाश्च तुर्पदास्त्रिपदाजाश्च षट्पदः विच्छन्दाजाश्च सच्छन्दाः सूची विहेशं व्यन्दतवा सहस्तो सह चन्द्र सखाप्रितः सह प्रमारेखया सप्तदेव्याः पूर्वे काम्पन्था मनुदश्यालीया अन्नवाले वीरे नदियो नरसमेन जज्जाग्रतो दूरमुदैति दैवन्तनुसुप्तस्यन्तथैवैति दूरङ्गमं ज्योतिखं ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मणिकिरो जये चणवन्ते विदते कुलीरः यदपूर्वं यच्छमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु जगप्रज्ञानमुतचेतो कृतिश्च योगिरन्तरमृतं प्रजाशोषमानरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं परिगृहीतममृतेन सर्वं माजेन जयसायते सप्ताहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजयोगोके यस्मिन् प्रतिष्ठिता रतिना भावेवारः यस्मिश्चित्तगुं सर्वबोधं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु देवजन्मनुकीयानेनीयते विसुभिर्वा जेन एव प्रतिष्ठं जडजिरं जविष्टं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ।